शुक्लाम्बरधरं विष्णुं शशिवर्णं चन्द्रं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटीतपोलचौराय तस्मै कृष्णाय नमः। संसारमहीरहस्य बीजाय चूडामणि कृतविदर्बलयी कृतवासुकी भवो भवतु भव्याय लीलाताण्डवपण्डितः लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलां बुधौ विधुमिव श्रीगौरवास्याम्बुजात् ज्ञातवाशेषं मितेन मतसा सिद्धान्तमुक्तावली ज्ञातवाशेषं मतं मितेन मतसा सिद्धान्तमुक्तावली गुधार्थां स्तनुते यथा मतिमहादेवः परेषां मुदे। तर्हि एतावत्पर्यन्तं कियत्पर्यन्तम् आगतम्? तर्हि एतावत्पर्यन्तं प्रतियोगितावच्छेदकावच्छिन्नानधिकरणं यद्धेत्वधिकरणं तद्वृत्यभावप्रतियोगितानवच्छेदकं यत्साधुतावच्छेदकम् इत्येतावत्पर्यन्तम् आगतम्। अत्र साध्यतावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणत्वं बोध्यं। नाम प्रतियोग्यनधिकरणत्वम् इत्यत्र प्रतियोगिनिष्ठाधेयतायां साध्यतावच्छेदकसम्बन्धावच्छिन्नत्वं। तर्हि प्रतियोगितावच्छेदकधर्मावच्छिन्नत्वं साध्यतावच्छेदकसम्बन्धावच्छिन्नत्वम् इति निवेशनीयम् इति। किमर्थम् इत्युक्तौ ज्ञानवान् सत्त्वादित्यादौ सप्ताधिकरणघटादेः विषयतया ज्ञानाधिकरणत्वेपि नक्षतिः इति। अन्यथा किं भवति? ज्ञानवान् सत्त्वादित्यत्र वस्तुगत्या किं? ज्ञानवान् सत्त्वादिति समीचीनं स्थलं। तर्हि तत्र साध्यतावच्छेदक तर्हि किं भवति इत्युक्तौ एकं निमिषम्। साध्यतावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणत्वम् इत्यनेन साध्यतावच्छेदकं प्रकृते किं भवति? वस्तुगत्या अत्र किम् इत्युक्तौ अयं व्यभिचारी हेतुः तदेकं। यतः ज्ञानाभावात् समवायेन समवायसम्बन्धेन ज्ञानवान् समवायसम्बन्धेन सत्त्वादिति स्थलं। तर्हि समवायसम्बन्धेन ज्ञानाभाववति घटादौ सत्त्वस्य सत्त्वात् अयं व्यभिचारी। तर्हि तत्र किं वक्तव्यं? सत्ताधिकरणे घटादौ विद्यमानः अभावः ज्ञानाभावः समवायसम्बन्धेन ज्ञानाभावः तादृशाभावे प्रतियोगितावच्छेदकमेव साध्यतावच्छेदकीभूत ज्ञानत्वं भवति इति वक्तव्यम्। किन्तु इदानीं प्रतियोग्यनधिकरणत्वम् इत्यत्र प्रतियोग्यधिकरणत्वं साध्यतावच्छेदकसम्बन्धेन इति यदि न उच्यते तर्हि विषयितासम्बन्धेन ज्ञानरूपप्रतियोगिनः अधिकरणमेव घटादिरूपव्यभिचारनिरूपकाधिकरणं भवति, न तु प्रतियोग्यनधिकरणं। प्रतियोग्यनधिकरणं यद्धेत्वधिकरणम् इत्यपेक्षितं खलु। तर्हि सर्वमपि किं सत्ताधिकरणं सर्वमपि घटादिः प्रतियोग्यधिकरणमेव भवति, प्रतियोग्यनधिकरणं न भवति इति कृत्वा तत्र किं सत्ताभाव ज्ञानाभावः तत्र घटकः न स्यात् इति क्लेशः। अतः किं वक्तव्यं? साध्यतावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणत्वम् इति वक्तव्यं। तर्हि प्रतियोग्यधिकरणत्वम् अधिकरणभिन्नत्वम्। तर्हि समवायसम्बन्धेन ज्ञानरूपप्रतियोगिनः अधिकरणम् आत्मा, तद्भिन्नं च घटादिः सत्ताधिकरणं, तद्वृत्तिर्यभावः सः प्रतियोगिव्यधिकरणः साध्याभावः एव, तदीयप्रतियोगितावच्छेदकमेव ज्ञानत्वम् इति कृत्वा वार्यते। तत्र आशंका क्रियते, ननु प्रतियोगितावच्छेदकसम्बन्धेनैव प्रतियोग्यनधिकरणत्वम् उच्यतां तावतापि ज्ञानवान् सत्त्वादित्यादावदिप्रसङ्गात् अनधिप्रसङ्गात् प्रतियोगितावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणं यद्धेत्वधिकरणम् इत्युक्तावपि ज्ञानवान् सत्त्वादित्यत्र वारयितुं शक्यते। प्रतियोगितावच्छेदकसम्बन्धः प्रकृते समवायसम्बन्धः इति स्वीक्रियते इति कृत्वा एव तत्र समवायसम्बन्धेन ज्ञानाधिकरणम् आत्मा, तद्भिन्नं सत्ताधिकरणं गुणः घटादिः इति भवति इति कृत्वा एव आत्मव्याप्तिर्वारयितुं शक्यते खलु इति आशङ्कायाम् उच्यते। इत्थञ्चेति साध्यतावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणत्व विवक्षणे च इत्यर्थः। नाम तावता अतिव्याप्तिवारणं न सम्भवति। यतः प्रतियोगितावच्छेदकसम्बन्धः किं भवति? विषयता अपि प्रतियोगितावच्छेदकसम्बन्धः यः कश्चित् भवति। यः सम्भावितः प्रतियोगितावच्छेदकसम्बन्धः स सर्वोऽपि प्रतियोगितावच्छेदकः इति वक्तुं शक्यते। यथा वा समवायसम्बन्धः
प्रतियोगितावच्छेदकस्य स्यात् तद्वदेव विषयितापि प्रतियोगितावच्छेदकः स्यात् सम्भवति ज्ञानस्य विषयितापि सम्बन्धः तर्हि तेन सम्बन्धेन च गतिव्याप्तिः स्यात् इत्यतः साध्यतावच्छेदकसम्बन्धेन इत्येव तत्र वक्तव्यम् इति न क्षतिः साध्यतावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणत्वविवक्षणे च इत्थं च इत्यतः क्षम्यतां तथा नास्ति इत्थं च इत्यस्य खलु अवतारः तर्हि साध्यतावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणत्वमिति ज्ञानवान् सत्त्वात् इत्यत्र अतिव्याप्तिवारणाय निवेशितं खलु इति उक्तं चेत् तर्हि तत्र समाधानं किमुच्यते ज्ञानवान् सत्त्वादित्यत्र प्रतियोगितावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणत्वमित्येव निवेश्यतां तावतापि तत्र प्रतियोगितावच्छेदकसम्बन्धः समवायसम्बन्धः इति समवायसम्बन्धमादाय तत्र अतिव्याप्तिर्वारयितुं शक्यते इति चेत् तर्हि इत्थञ्च वह्निमान् धूमादित्यादौ धूमाधिकरणे समवायेन वह्नेः वह्निविरहस्य सत्त्वेऽपि न क्षतिः यदि प्रतियोगितावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणत्वम् इति निवेश्यते यद्यपि ज्ञानवान् सत्त्वादित्यत्र अतिव्याप्तिर्न स्यात् तथापि वह्निमान् धूमादित्यातर अव्याप्तिः स्यात् किमर्थं प्रतियोगितावच्छेदकसम्बन्धः तत्र समवायसम्बन्धः इति स्वीकृत्य वह्नेः अधिकरणं वह्न्यवयः समवायसम्बन्धेन तदनधिकरणं यद्धेत्वधिकरणं धूमाधिकरणं पर्वतः तद्वृत्त्यभावः वह्निभावः इति कृत्वा तादृशाभावीयप्रतियोगितावच्छेदकमेव वह्नित्वं भवति इति कृत्वा अव्याप्तिः स्यात् तद्वारणार्थं साध्यतावच्छेदकसम्बन्धेन इत्येव वक्तव्यम् इत्येतावत्पर्यन्तम् आगतम् वह्निविरहवसत्त्वेऽपि तथा च प्रतियोगितावच्छेदकसमवायसम्बन्धेन प्रतियोगिव्यधिकरणतादृशाभावप्रतियोगितावच्छेदकत्वात् वह्नित्वस्य अव्याप्तिः न ज्ञातम् साध्यतावच्छेदकसम्बन्धावच्छिन्नत्वेन अग्रिमप्रतियोगिताविशेषणे तु सम्बन्धद्वयप्रवेशनेन गौरवं तर्हि मास्तु अत्र प्रतियोगितावच्छेदकसम्बन्धेन प्रतियोग्यनधिकरणं यद्धेत्वधिकरणम् इति भवतु तद्वृत्तिः यः भावः सः साध्यतावच्छेदकसम्बन्धावच्छिन्नप्रतियोगिता कः इति तत्र साध्यतावच्छेदकसम्बन्धावच्छिन्नत्वं निवेश्यताम् तर्हि लक्षणं कथं भवति प्रतियोगितावच्छेदकसम्बन्धेन प्रतियोगितावच्छेदकधर्मेण च प्रतियोग्यनधिकरणं यद्धेतुतावच्छेदकसम्बन्धेन हेत्वधिकरणं तद्वृत्तिः यः साध्यतावच्छेदकसम्बन्धावच्छिन्नप्रतियोगितः भावः तादृशाभावीयप्रतियोगितानवच्छेदकं यत् साध्यतावच्छेदकं तदवच्छिन्नसामानाधिकरण्यम् इति लक्षणं पर्यवस्यति इति चेत् तर्हि अत्र प्रतियोगितावच्छेदक अवच्छिन्नत्वं पुनः अभावे पुनः साध्यतावच्छेदकसम्बन्धावच्छिन्नप्रतियोगिताकत्वम् इति द्वयं निवेशनीयं यदि अत्रैव साध्यतावच्छेदकसम्बन्धावच्छिन्नत्वं प्रतियोगिनिष्ठाधेयतायां निवेश्यते तर्हि सः अभावः स्वतः एव साध्यतावच्छेदकसम्बन्धावच्छिन्नप्रतियोगिताको भवति अर्थतः तत्रैव पर्यवस्यति अन्यसम्बन्धेन तादृशाभावः प्रतियोग्यनधिकरणहेत्वधिकरणवृत्तिर्न भवति इति कृत्वा अतः किं पुनः द्वयं प्रतियोगितावच्छेदकसम्बन्धावच्छिन्नत्वं प्रतियोगिनिष्ठाधेयतायां साध्यतावच्छेदकसम्बन्धावच्छिन्नत्वम् अभावीयप्रतियोगितायाम् हेतुसमानाधिकरणाभावीयप्रतियोगितायाम् इति गौरवं भवति अतः एकमेव निवेश्यते यत् साध्यतावच्छेदकसम्बन्धावच्छिन्नत्वम् आधेयतायाम् इति जातम् न क्षतिः नाव्याप्तिः समवायेन वह्न्यभावस्य साध्यतावच्छेदकसंयोगेन प्रतियोग्यनधिकरणहेत्वधिकरणवृत्तित्वाभावः तर्हि किं भवति पूर्वं किमुक्तं वह्निमान् धूमादित्यत्र समवायेन वह्न्यभावः खलु तर्हि समवायेन यः वह्न्यभावः सः साध्यतावच्छेदकसम्बन्धेन वह्न्यनधिकरणहेत्वधिकरणवृत्तिर्न भवति समवायसम्बन्धेन वह्न्यभावः संयोगसम्बन्धेन वह्न्यनधिकरण भिन्न हेत्वधिकरणवृत्तिरित्येव न भवति इति कृत्वा एव क्लेशो नास्ति यतः यद् हेत्वधिकरणं तत् संयोग साध्यतावच्छेदकसम्बन्धेन प्रतियोग्यधिकरणमेव भवति प्रतियोग्यनधिकरणं न भवति इत्येतावदेव तत्र ग्रहणमेव न सम्भवति इति कृत्वा वह्नेः ग्रहणमेव न सम्भवति इत्यतः समवायेन वह्न्यभावस्य तु सुतरामेव तत्र प्रवेशः नैव सम्भवति किन्तु घटादीनामेव प्रतियोगित्वेन ग्रहणं कर्तव्यं भवति इति कृत्वा तत्र अव्याप्तिर्वार्यते इति जातम् इदानीं पुनः त्रेधा विकल्पः इति अस्य भवति प्रतियोगिवैयधिकरण्यम् इत्यस्य त्रेधा अर्थवर्णनं क्रियते किं प्रतियोगितावच्छेदकावच्छिन्नस्य यस्य कस्यचित् प्रतियोगिनः अनधिकरणत्वम् अथवा प्रतियोगितावच्छेदकावच्छिन्न सामान्यस्य अनधिकरणत्वम् अथवा यत्किंचित् यत् प्रतियोगितावच्छेदकं तदवच्छिन्नानधिकरणत्वं हेतुमतः इति त्रेधा विकल्पे दूषणं तर्हि प्रथमपक्षस्य अर्थः कः प्रतियोगितावच्छेदकविशिष्टं यद्यत्किंचित् प्रतियोगितावच्छेदकविशिष्टं यद्यत्किंचित् तदनधिकरणं यद्धेत्वधिकरणम् इत्यर्थः
द्वितीयस्य तु प्रतियोगितावच्छेदकविशिष्टं यद्यत् तस्यैव प्रतियोगितावच्छेदकावच्छिन्न सामान्यम् इत्यपि प्रयोगः। अन्यद् यत्किञ्चित्त्वं प्रतियोगितावच्छेदके यत्किञ्चित् यत् प्रतियोगितावच्छेदकं तदवच्छिन्नानधिकरणत्वम् इति किमुच्यते प्रकृते प्रतियोग्यानधिकरणत्वम् इत्यनेन। तर्हि आद्ये किमस्ति इत्युक्तौ आद्ये कपिसंयोगी एतद्वृक्षत्वात् इत्यत्र तथैवाव्याप्तिः। किमर्थं कपिसंयोगाभावप्रतियोगितावच्छेदकावच्छिन्नः वृक्षावृत्तिकपिसंयोगोऽपि भवति तदनधिकरणं वृक्षः। तर्हि प्रतियोगितावच्छेदकं कपिसंयोगत्वं तद्विशिष्टः विशिष्टं यद् यत्किञ्चित् प्रतियोगी वृक्षावृत्तिकपिसंयोगः। वृक्षावृत्तिकपिसंयोगस्य अधिकरणं वृक्षभिन्नं यत्किञ्चित् तद्भिन्नं यद्धेत्वधिकरणम् एतद्वृक्षः तद्वृत्तिः पुनः कपिसंयोगाभावः इति कृत्वा अव्याप्तिः तदवस्थ एव। द्वितीयः किं भवति? द्वितीये तु प्रतियोगिव्यधिकरणाभ किम् एकं निमिषम् अत्र अधः किं दत्तं तत्सामान्यस्य इत्यस्य प्रतियोगितावच्छेदकावच्छिन्नसामान्यस्य नाम त्रेधा विकल्पे द्वितीयप्रकल्पं विवृणोति। यत्किञ्चिदिति यत्किञ्चित् यत् प्रतियोगितावच्छेदकं तदवच्छिन्नसामान्यस्य वा इत्यर्थः तदवच्छिन्नसामान्यस्य वा। तर्हि द्वितीयपक्षे किमस्ति? प्रतियोगिव्यधिकरणाभावः नाम प्रतियोगितावच्छेदकावच्छिन्नस्य सर्वस्य अनधिकरणम् प्रतियोगितावच्छेदकावच्छिन्न सामान्यानधिकरणं यद्धेत्वधिकरणम् इत्युच्यते चेत् प्रतियोगिव्यधिकरणाभावः एव न प्रसिद्ध्यति। किमर्थं? पूर्वक्षणवृत्तित्वविशिष्ट स्वाभाव अभावात्मक प्रतियोगी सर्वस्यैव अभावस्य पूर्वक्षणवृत्तित्वविशिष्ट स्वाभावात्मक प्रतियोगी समानाधिकरणत्वात्। किं स्मरसि वा? तर्हि घटाभावस्य नाम वस्तुगत्या वन्यमान् धूमादित्यत्र किमिति स्वीकर्तव्यं? घटाभावः तत्र हेतुसमानाधिकरणः तर्हि वस्तुगत्या सः प्रतियोगिव्यधिकरणः अपि भवेत्। किन्तु घटाभावस्य प्रतियोगी कः? घटः। घटाभावाभावोऽपि वा? भावाभावः घटस्वरूपः। एवं पूर्वक्षणवृत्तित्वविशिष्टः यः घटाभावः पूर्वक्षणवृत्तित्वविशिष्टः यः घटाभावः सः पूर्वक्षणे एव वर्तते। उत्तरादिक्षणेषु सः नास्ति। तर्हि क्षणद्वयं स्वीकरोतु पूर्वक्षणः उत्तरक्षणः। पूर्वक्षणेपि घटाभावः विद्यते उत्तरक्षणेपि घटाभावः विद्यते। वस्तुगत्या घटाभावः यदि नाम प्रतियोग्यधिकरणे स्वाभावः न सम्भवति इति खलु नियमः। वस्तुगत्या साधारणतया प्रतियोग्यधिकरणे तद् अतएव खलु अभावप्रतियोगिनोः विरोधः। यत्र घटाभावः भवति तत्र घटः न भवति। इदानीं पूर्वस्मिन् क्षणे यः घटाभावः सः उत्तरस्मिन् क्षणे अपि घटाभावः विद्यते। किन्तु पूर्वक्षणवृत्तित्वविशिष्टः यः घटाभावः सः उत्तरस्मिन् क्षणे अस्ति वा? नास्ति। किन्तु उत्तरस्मिन् क्षणे घटाभावः अस्ति वा न वा? अस्ति। तर्हि अयं यः घटाभावः उत्तरक्षणे विद्यमानः सः पूर्वक्षणवृत्तित्वविशिष्टघटाभावस्य अभाव समानाधिकरणः। पूर्वक्षणवृत्तित्वविशिष्टः यः घटाभावः तस्य अभावः उत्तरक्षणे विद्यमानः। एतादृशः यः पूर्वक्षणवृत्तित्वविशिष्टघटाभावस्य अभावः सः उत्तरक्षणे विद्यमानघटाभावस्य समानाधिकरणः। तर्हि किं जातं? प्रतियोग्यधिकरणे एव स्वाभावः विद्यते चेत् तर्हि सुतराम् अन्यत्र तु विद्यते एव। तर्हि किं जातम्? एवं रीत्या घटाभावस्य इदम् एवं विशिष्टं शुद्धान्नातिरिच्यते इति एकः नियमः स्वीकृतः। तर्हि पूर्वक्षणवृत्तित्वविशिष्टघटाभावाभावः घटाभावाभावसदृशः समानः। तर्हि घटाभावस्य प्रतियोगी यथा घटः तद्वत् पूर्वक्षणवृत्तित्वविशिष्टघटाभावाभावोऽपि। तर्हि यत्र घटाभावः विद्यते तत्रैव पूर्वक्षणवृत्तित्वविशिष्टघटाभावाभावोऽपि विद्यते। तर्हि किं जातं? हेत्वधिकरणे धूमाधिकरणे विद्यमानः यः घटाभावः सः पूर्वक्षणवृत्तित्वविशिष्टघटाभावाभावाधिकरणेऽपि विद्यते। तर्हि किं जातम्? इदं यद्धेत्वधिकरणं पूर्वक्षणवृत्तित्वविशिष्टघटाभावाभावस्य अधिकरणमिति जातं। तर्हि प्रतियोग्यनधिकरणं हेत्वधिकरणम् इत्येव न प्रसिद्ध्यति। सर्वमपि हेत्वधिकरणं प्रतियोग्यधिकरणमेव भवति इति कृत्वा सर्वस्यैव अभावस्य अतएव उच्यते
सर्वस्यैव अभावस्य पूर्वक्षणवृत्तित्वविशिष्ट स्वाभावात्मक प्रतियोगि समानाधिकरणत्वात् पूर्वक्षणवृत्तित्वविशिष्टं यत् स्वं स्वशब्देन घटाभावः पूर्वक्षणवृत्तित्वविशिष्टं यत् स्वं तदभाव समानाधिकरण तदभावात्मक प्रतियोगि समानाधिकरणत्वात् तदाभावात्मक प्रतियोगि नाम घटः आत्मक प्रतियोगि समानाधिकरणत्वात् तदेव अत्र विव्रियते पूर्वक्षणवृत्तित्वविशिष्टस्य स्वस्य घटाभावादेः यः अभावः तदात्मकस्येत्यर्थः एवं खलु पूर्वक्षणवृत्तित्वविशिष्टः यः घटाभावः तस्य यः अभावः सः घटस्वरूपः तदेव घटाभावस्य प्रतियोगी अपि भवति इति स्वीकृत्य घटाभावाद्यधिकरणे अपि पूर्वक्षणवृत्तित्वविशिष्ट घटाभावादेः अभावस्य उत्तरक्षणावच्छेदेन सत्त्वात् तदेव उक्तं खलु द्वितीय पूर्वक्षणम् उत्तरक्षणम् अरे पूर्वक्षणवृत्तित्वविशिष्टस्य घटाभावस्य अभावः उत्तरक्षणे घटाभावाधिकरणे एव वर्तते इति आगच्छति न च पूर्वक्षणवृत्तित्वविशिष्टस्य घटाभावादेर् अभावः स्वाभावस्य प्रतियोगी न घटाभावादेरिति वाच्यम् तर्हि किमुच्यते पूर्वक्षणवृत्तित्वविशिष्ट घटाभावस्य यः अभावः न घटाभावादेर्यः अभावः सः स्वाभावस्य प्रतियोगी नाम पूर्वक्षणवृत्तित्वविशिष्ट घटाभावस्य प्रतियोगी न तो घटाभावस्य प्रतियोगी न तो घटाभाव नाम शुद्ध घटाभावस्य न प्रतियोगी किन्तु पूर्वक्षणवृत्तित्वविशिष्ट घटाभावस्यैव प्रतियोगी भवति इति चेन्न पूर्वक्षणवृत्तित्वविशिष्टस्य घटाभावादेर्यः अभावः तदभावस्य पूर्वक्षणवृत्तित्वविशिष्ट घटाभाव अनतिरिक्ततया नाम इदानीं पश्यतु चतुर्थाभावः पूर्वक्षणवृत्तित्वविशिष्टस्य घटाभावस्य यः अभावः तस्य यः अभावः तृतीयाभावः तृतीयाभावः प्रथमाभावस्वरूपः अयं यः अभावः सः पूर्वक्षणवृत्तित्वविशिष्ट घटाभावापेक्षया न अतिरिक्तः एतावत्पर्यन्तं किमुक्तं पूर्वक्षणवृत्तित्वविशिष्टः यः घटाभावः प्रथमाभावः तस्य यः अभावः द्वितीयाभावः तस्य प्रतियोगी प्रथमाभाव एव भवति न तु शुद्धः घटाभावः भवति किन्तु पूर्वक्षणवृत्तित्वविशिष्टः एव घटाभावः भवति इति उक्तम् इदानीं किं वदति भवतु अयं यः प्रथमाभावः सः तृतीयाभावात्मकौ वा न वा तृतीयाभावः प्रथमाभावस्वरूपः तर्हि जानामि पूर्वक्षणवृत्तित्वविशिष्टस्य घटाभावादेर्यः अभावः नाम द्वितीयाभावः तदभावस्य तृतीयाभावस्य पूर्वक्षणवृत्तित्वविशिष्ट घटाभाव अनतिरिक्ततया विशिष्ट घटाभाव प्रतियोगिनः तस्य शुद्ध घटाभाव प्रतियोगित्वात् न अतिरिच्यते इति न्यायेन अतः एवं रीत्या तु अत्र कर्तुं न शक्यते शुद्ध घटाभाव प्रतियोगित्वात् तथा च प्रतियोग व्यधिकरणाभाव प्रसिद्ध्या असंभवः इति भावः जातः इदानीं किं प्रश्नः कः प्रश्नः न च वह्निमान् धूमादित्यादौ तत्र घटाभावात्मकतया भवतु तर्हि तस्य उपरि प्रश्नः कः कृतः न च वह्निमान् धूमादित्यादौ मुक्ताल्या घटाभावादेः पूर्वक्षणवृत्तित्वविशिष्ट स्वाभावात्मक प्रतियोग्यनधिकरणत्वं यद्यपि पर्वतादे प्रतियोग्यनधिकरणत्वं घटाभावे जो वन्यभावः तस्य घटाभावात्मकतया घटाभावस्य वन्यरपि प्रतियोगी अन्तिमः अत्र किमुच्यते इदानीं साध्यतावच्छेदकसम्बन्धेन खलु प्रतियोग्यनधिकरणत्वम् उक्तम् पूर्वक्षणवृत्तित्वविशिष्ट स्वाभावः स्वाभावात्मकः प्रतियोगी स्वरूपसम्बन्धेन खलु विद्यते न तु संयोगसम्बन्धेन
तर्हि साध्यतावच्छेदकसम्बन्धेन तु तादृशप्रतियोगिनः अनधिकरणमेव हेत्वधिकरणं भवति इति कृत्वा सम्भवति खलु। प्रतियोगिव्यधिकरण अप्रसिद्धिः इति यदुक्तं तन्न सम्भवति। कथं प्रतियोगिव्यधिकरणाभाव अप्रसिद्धिरिति चेत् घटाभावे यः वह्न्यभावः तस्य घटाभावात्मकतया घटाभावस्य वह्निरपि प्रतियोगी। तर्हि किं भवति इदानीं घटाभावे वह्निरस्ति वा? तर्हि घटाभावे वह्निर्नास्ति। अभाव अधिकरणकः अभावः अधिकरणीभूताभावस्वरूपः इति किञ्चित् मतं। तर्हि घटाभावस्य यथा घटः प्रतियोगी तद्वद् वह्निरपि प्रतियोगी। किमर्थं घटाभावः वह्न्यभावात्मकः संजातः, तस्य प्रतियोगी वह्निरपि, तस्य च साध्यतावच्छेदकसम्बन्धेन प्रतियोग्यधिकरणत्वं प्रसिद्ध्यति। अतः प्रतियोग्यधिकरणमेव हेत्वधिकरणं भवति साध्यतावच्छेदकसम्बन्धेन इति कृत्वा पुनः प्रसिद्धिः तदवस्थैव। इति चेत् यदि च घटाभावादौ वह्न्यभावादिर्भिन्न इत्युच्यते तथापि धूमाभावान् वह्न्यभावादित्यादि तर्हि अधिकरणीभूत अभावाधिकरणकः अभावः अधिकरणीभूताभावस्वरूपः इति मतं नाङ्गीक्रियते चेत् तत्र क्लेशः नास्ति। यतः घटाभावस्य प्रतियोगी वह्निर्न भवति इति चेत् तथापि अभावसाध्यकसद्धेतुकस्थले धूमाभावान् वह्न्यभावात् इत्यत्र किं भवति? तत्र साध्यतावच्छेदकसम्बन्धः स्वरूपसम्बन्धेन, तेन च सम्बन्धेन सर्वस्यैवाभावस्य पूर्वक्षणवृत्तित्वविशिष्ट स्वाभावात्मक अत्र अभावः अधिकः भवति। स्वशब्देन तत्र घटाभावः स्वीकृतश्चेत् अत्र किं यत्किञ्चित् स्वीकरोतु, स्वरूपसम्बन्धः एव खलु। नाम यत्र साध्यतावच्छेदकः स्वरूपसम्बन्धः सद्धेतुः तत्र स्थले स्वरूपसम्बन्धेन पूर्वक्षणवृत्तित्वविशिष्ट स्वाभावात्मक प्रतियोगी समानाधिकरणमेव भवति सर्वोऽपि भावः इति कृत्वा तत्र तु अव्याप्तिः तदवस्थे इति कृत्वा प्रतियोगितावच्छेदकावच्छिन्नस्य सामान्यस्य प्रतियोग्यनधिकरणत्वं प्रतियोगिनः अनधिकरणत्वम् इति न वक्तव्यम्। तर्हि तत्र व्याख्याने किमुच्यते? घटाभावात्मकतया अभावाधिकरणाका अभावस्य अधिकरण अनतिरिक्तत्वात् इति भावः। तदेव घटाभावे यः वह्न्यभावः इति यः पक्षः उक्तः तत्र अभावाधिकरणका अभावः अधिकरणीभूता अभाव अनतिरिक्तत्वात् इति भावः। इत्यादौ इत्यादिना अभावसाध्यकसद्धेतुमात्रपरिग्रहः स्वरूपसम्बन्धयति। तदेव धूमाभावान् वह्न्यभावात् इत्यादौ इत्यत्र आदिशब्देन यत्र स्वरूपसम्बन्धेन सद्धेतुस्थलं यद्यदस्ति तत्सर्वं स्वीक्रियताम्। तत्र सर्वत्र तु पूर्वक्षणवृत्तित्वविशिष्ट स्वाभावात्मकप्रतियोग्यनधिकरणाप्रसिद्धेः अव्याप्तिः तदवस्थैव। अभावीयविशेषणतया पूर्वक्षणवृत्तित्वविशिष्ट स्वाभावेति पूर्वक्षणवृत्तित्वविशिष्टं यत् स्वं घटाभावादि तदभावात्मके इत्यर्थः।